सर्वेभ्यः स्वागतम्। पूर्वस्मिन् दिने अस्माभिः उभौसाभ्यासस्य प्राणिनिषति तावत्पर्यन्तम् अधीतम्। सम्प्रति तदग्रे पश्यामः। तत्र आदौ मङ्गलमाचरामः। येनाक्षरसमाम्नाजमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं पररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयते केचन विचाराः अत्र निक्षिप्ताः वर्तन्ते। तत्र आदौ उच्छी विवासे इति धातोः सन्नन्तरूपं पश्यामः। ह्यः पाठितेषु विषयेषु संशयः अस्ति वा इति एकवारम् आलोचयन्तु। अस्ति चेत् सन्देशं प्रेषयन्तु पुनः। तत्र उच्छे विवासे इति धातुः। उच्छे इत्यत्र ईकारस्य इत्संज्ञा। ईदित् धातुः श्विदितो निष्ठायाम् उच्छूनः इत्यादौ इडाभावाय तत् उच्छ इति अवशिष्यते। उच्छ इदानीम् उच्छितुमिच्छति इत्यर्थे तस्मात् सन् प्रत्ययो भवति। उच्छ सा इत्यस्ति। सम्प्रति संज्ञोः इति द्वित्वं कर्तव्यम्। संज्ञो हि द्वित्वे कर्तव्ये इति। कस्य द्वित्वं कर्तव्यम् इदानीम् इति चेत् अयम् अजादिः धातुः सन्नन्तस्य यगन्तस्य प्रथमस्य एकाचः द्वेस्तः आदिभूतात् च परस्य तु द्वितीयस्य इति खलु उक्तम्। इदानीम् अयम् अजादिर्धातुः इति कृत्वा द्वितीयस्य एकाचः अत्र द्वित्वं कर्तव्यं भवति। द्वितीयः एकाच् भवति ततः पूर्वम् अयं सेट् धातुः इति कृत्वा इडागमः जायते। सनः इडागमः भवति चेत् आर्धधातुकस्येट् बलादेः इडागमे सति उच्च ईशा इत्यस्ति। सम्प्रति द्वितीयस्य एकाच् भागस्य द्वित्वं वक्तव्यम्। द्वितीयः एकाच् भवति अत्र छिस् इति शब्दः। छिस् इति छिस् इति द्वितीयः एकाच्। प्रथमः एकाच् भवति उच्छ। छिस् इति द्वितीयः। त्रयः एकाचः अत्र वर्तन्ते। द्वितीयस्य एकाचः द्वित्वं भवति। छिस् अस्ति। अत्र इदानीं संशयो वर्तते।
छिस् इत्यत्र तत्र पश्यन्तु उच्छीति उच्चारणं कृतं यथा एवं प्राप्तम् उच् इति तदा छेच इति सूत्रेण तुगागमः जायते ह्रस्वस्य छेपरे तुक्स्य संहितायां यदा संहिता या उच्चारणं क्रियते अयम् एकः धातुः इति कृत्वा संहितया उच्चारणं कर्तव्यं तदा उच् इति वक्तव्यं तदा तु ह्रस्वस्य छेपरे तुक्स्यात् तुगागमः जायते ह्रस्वस्य तदा ऊत् छि इति स्थिते इदानीं श्चुत्वं भवति स्तोश्चुनाश्चुः इति ततः ऊच् एवम् अयं धातुः निष्पन्नः उच् इति अतः अयं चकारः यः श्रूयते सः तुकः तुकि सति श्चुत्वे सति निष्पन्नः सम्प्रति छिस् इत्यस्य द्वित्वे द्वित्वं कर्तव्यं तदा किं भवति इति पश्यामः तुगागमः कृतः अस्ति इदानीं छिस् इत्यस्य चकारविशिष्ट इत्युक्ते तुग्विशिष्टस्य एव द्वित्वं कर्तव्यं भवति नन्द्रासंयोगादेः इत्यस्ति अचः परे नदराः न अयं दकारो न तुक् तकारः तस्मात् अत्र निषेधोऽपि नास्ति तुग्विशिष्टस्यैव द्वितीयस्य एकाचः छिस् इत्यस्य द्वित्वं वक्तव्यं तथा छिस् छिस् इदानीं पूर्वोऽभ्यासः हलादिशेषः इति वक्तव्यम् अभ्यासस्य आदिः हल् शिष्यते कोऽत्र आदिः हल् इत्युक्ते चकारः अल्पप्राणः यः श्रूयते सः इति वक्तव्यं तर्हि सः तुकि सति तुकः श्चुत्वे सति निष्पन्नः प्रकृते चकारः श्चुत्वं कुत्र वर्तते श्चुत्वं कुत्र वर्तते पूर्वत्रासिद्धे वर्तते मया तत्र लिखितं चकारविशिष्टः छिस् इत्यस्ति अल्पप्राणचकारविशिष्टः तथा तु द्वित्वं न भवति खलु इति एकः संशयः कुतः स्तोश्चुनाश्चुः इति श्चुत्वेन निष्पन्नः खलु चकारः स्तोश्चुनाश्चुः इति सूत्रम् असिद्धकाण्डे वर्तते त्रिपाद्यां वर्तते अतः द्वित्वे कर्तव्ये श्चुत्वस्य असिद्धत्वात् तकारविशिष्टस्य द्वित्वं कर्तव्यम् इदानीं कस्य तु इत्यस्याम् अवस्थायां द्वित्वं कर्तव्यं भवति इति संशयः यदा एवं द्वित्वं क्रियते छिस् इति उच्चारणे क्लेशः भवेत् किन्तु हलादिशेषः इत्येवम् अभ्यासस्य आदिः हल् शिष्यते अन्ये हलो लुप्यन्ते ततश्च अभ्यासे तकार आद्यः हल् तकारः तस्यैव श्रवणं भवेत् इदानीं रूपं तु अनिष्टं स्यात् उतिच्छिषति इति अनिष्टं रूपं स्यात् इति प्रश्नः अस्ति यतोहि अत्र असिद्धत्वात् चकारस्य तदा उच्यते पूर्वत्रासिद्धीयमद्वित्वे इत्यस्ति पूर्वत्रासिद्धीयम् अद्वित्वे अद्वित्वे द्वित्वविषयादन्यत्र पूर्वत्रासिद्धम् इत्यस्य कोऽभिप्रायः अस्य वार्तिकस्य अर्थः इत्थं तात्पर्यं ग्राह्यं मया असकृदुक्तं च पूर्वत्रासिद्धीयं यत् कार्यं भवति द्वित्वात् प्राक् प्राप्तमस्ति तत्र पूर्वत्रासिद्धम् इत्यधिकारो वर्तते प्रतिसूत्रं तस्य अनिर्देशार्थं योगे योगे उपतिष्ठते पूर्वत्रासिद्धम् इति तत्र प्रतिसूत्रम् उपस्थितस्य सूत्रस्य अर्थः पूर्वविषये इदमसिद्धं स्यात् इति उच्यते
तदा पूर्वग्रहणेन द्वित्वातिरिक्तस्य पूर्वस्य ग्रहणम् इति उक्तम्। द्वित्वस्य पूर्वग्रहणेन ग्रहणं न, द्वित्वातिरिक्तस्य पूर्वत्वेन ग्रहणम्। एवञ्च पूर्वं प्रति परमसिद्धं स्यादिति द्वित्वातिरिक्तपूर्वं प्रति परमसिद्धं स्यात् इत्यर्थः। द्वित्वविषये पूर्वग्रहणेन तस्य अग्रहणात् तद्विषये परस्य असिद्धत्वं नास्ति इति लभ्यते। तस्मात् प्रकृते द्वित्वे कर्तव्ये पूर्वं संशयः आसीत् स्तोश्चनाश्चुः इत्येवं तस्य शुक्तस्य असिद्धत्वात् तकारविशिष्टस्य द्वित्वं स्यात् अभ्यासे तकारः श्रूयेत इति शङ्का आसीत्। सा शङ्का इदानीं निरस्ता। कुतः? शुत्वस्य द्वित्वविषये शुत्वस्य असिद्धत्वं नास्ति। तस्मात् शुत्वप्रवृत्त्यनन्तरमेव अत्र द्वित्वम् इति वक्तव्यं भवति। एवञ्च शिशिति अवस्थायां द्वित्वं भवति द्वितीयस्य एकाद्भागस्य। इदानीं रूपसिद्धिं पश्यामः। अभ्यासस्य आदिः हल् शिष्यते, अन्ये हलो लुप्यन्ते। एवं भवति। अन्ये हलो लुप्यन्ते इत्युक्ते ओ इति अस्ति, चीति शिष्यते, चकारसकारयोः निवृत्तिः भवति। अनन्तरं उचिच्छि स आ उचिच्छिस इति अस्ति। इणः परत्वात् सकारस्य षत्वम् उचिच्छिषति इति रूपं भवति। उचिच्छिषति इदं रूपं सिद्धान्ते साधु वर्तते। अत्र इदानीं संशयो वर्तते। भवतु तत्र शुत्वस्य असिद्धत्वं नास्ति इत्यतः चकार एव शिष्यते, शुत्वं पूर्वं प्रवर्तते, ततः परं चकारघटितस्यैव अल्पप्राणचकारघटितस्यैव द्वित्वं भवति। अभ्यासे चकार एव श्रूयते, उचिच्छिषते इति रूपम् इत्युक्तं। किन्तु अयं चकारः कथं निष्पन्नः? तुका निष्पन्नः। तुक् अस्ति। अभ्यास इदानीं यदा तुकः स्थाने निष्पन्नः चकारः अस्ति तद्विशिष्टस्य द्वित्वं कृतम्। अभ्यासस्य आदिः हल् शिष्यते, शिस् इत्यत्र शिस् इत्यत्र आदिः हल् शिष्यते, अन्ये हलो लुप्यन्ते। परन्तु अस्य चकारस्य निमित्तं किं? चकारः। इदानीं तकारस्य श्रवणं स्यादिदानीम् इति आपाद्यते। पङ्क्तिं पश्यामः एकवारम्। हलादिशेषः उचिच्छिषति। तत्र शङ्कते चिस् इत्यस्य द्वित्वे हलादिशेषः पूर्वखण्डे चकारसकारयोः निवृत्तौ निमित्तावैदिकसंज्ञायेन तुकोऽपि निवृत्तेः तदादेशचकारस्य कथम् अभ्यासे श्रवणम् इति एवम्। इदानीं पूर्वम् अस्माभिः रूपसिद्धिः कृता। रूपसिद्धौ चकारस्य श्रवणं भवति इत्युक्तम्। वयं चकारः फले भेदो नास्ति। चकारस्य द्वित्वे कर्तव्येपि फले भेदो नास्ति। कोऽसौ चकारः? अस्माभिः महता प्रयासेन तुगागमं कृत्वा तुकः च्युत्वं सम्पाद्य तस्य शेषः भवति इति उक्तं। स एव इदानीं श्रूयमाणः तुकः चकारः इति। तुक्स्थानिकः चकारः इति उच्यते। सः कथम् अभ्यासे श्रूयते? नैव श्रूयते। कुतः? निमित्तापाये नैमित्तिकस्याप्यपायः इति वर्तते। तुकः निमित्तं किम्? चकारः। चकारः तत्र निमित्तद्वयं वर्तते। तुकि श्चुत्वे चवर्गेण योगे श्चुत्वं कृतं। तद्योगः इदानीं नास्ति। कुतः? अन्ये हलो लुप्यन्ते इति खलु उक्तं। तदा श्चुत्वं शिष्यते वा? चवर्गः श्रूयते वा? नास्ति। कुतः?
यद्यपि तुकः अपि श्रवणं वक्तुं न शक्यते, तत् स्वीकृत्य उच्यते। यतोहि तुक् कदा उत्पन्नः? छकारे चे च चकारे सति ततः ह्रस्वस्य तुकागमः कृतः। तुकः स्थाने श्चुत्वं कृतम्। एवञ्च श्चुत्वं कर्तुं चवर्गयोगः अपेक्षितः, तुकः अपि चकारयोगः अपेक्षितः, चकारपरकत्वम् अपेक्षितम्, उभयं नास्ति। इदानीं भवतु तुकं कथञ्चित् अङ्गीकृत्य तुग्विशिष्टस्य, तदा चवर्गस्य श्रवणं कथं भवति? तकारस्थानिकचकारस्य श्रवणं कथं भवति इति प्रश्नः। तुकः अपि निवृत्तिः वक्तव्या, उभयोरपि निवृत्तिर्वक्तव्या अत्र। कुतः? चवर्गयोगे खलु, चवर्गयोगे तुकः श्चुत्वं कृतं। चवर्गः नास्ति चेत् निमित्तस्य अपाये नैमित्तिकस्य अपि अपायः, निवृत्तिः। अतः श्चुत्वस्य निवृत्तिः, चकारोः निवर्तते। अनन्तरं चकारमेव आश्रित्य तुगागमः, तुकः अपि निवृत्तिः भवति। चकारस्य निवृत्तौ, निमित्तस्य चकारस्य निवृत्तौ नैमित्तिकस्य तुकः अपि निवृत्तिर्भवति। एवञ्च निमित्तापाये नैमित्तिकस्यापि अपायः इति कृत्वा तुकः चकारस्य श्रवणम् अभ्यासे नास्ति। तर्हि रूपं किं सिद्ध्यते? रूपं तु इष्टमेव सिद्ध्यते, रूपं तु इष्टमेव सिद्ध्यते। तुकः निवृत्तौ चकारः अवशिष्यते, रूपं न सिद्ध्यते। तद् इतरत् सर्वं निवृत्तं भवति चेत् चकारस्यापि तकारस्यापि निवृत्तिः, तथा सति अभ्यासे श्रवणमेव न स्यात्, तस्य चकारस्य श्रवणमेव न स्यात्। चकारो नष्टः पूर्वमेव, हलादिशेष इति लोपे सति अयं संशयः उत्पन्नः खलु। तस्मात् उत्तरभागः नष्टः, च स इति भागः नष्टः, चकारमास्य श्रवणं कथं स्यात्? तुकः चकारः श्रूयते इति खलु उक्तम्, अल्पप्राणचकारः, तत् कथं सङ्गच्छताम् इति शङ्का। किन्तु तस्य उत्तरमस्ति, इदानीं श्रूयमाणः उचिच्छिषति इत्यत्र तुकः चकार एव। कथं? निमित्तापाये नैमित्तिकस्याप्युपायः इति न्यायः अनित्यः, प्रायेण नाश्रीयते इति यः शास्त्रे नाश्रीयते इति नगेशः कथयति, परन्तु सः न्यायः अनित्यः। अनित्यः इत्युक्ते तत्र गमकं किञ्चित् वक्तव्यं भवति। तत्र गमकमुच्यते तस्य न्यायस्य अनित्यत्वे चोषूडनुनासिके च इति अस्ति। रूपं भवति, रूपं लिखामि। उचिच्छिषति इति रूपम्। इदानीं चोषूडनुनासिके च इत्यस्ति। छोः इति निर्देशो वर्तते। एतत् सूत्रं किमर्थम् आरब्धम्? सतुकस्य छस्य वस्य च शकारः ऊठ् इत्येतौ आदेशौ भवतः यथाक्रमम् अनुनासिके क्वौ जलादौ किति, अनुनासिके क्वौ एवं जलादौ इति प्रत्यये च। यथा उदाहरणमस्ति, पृच्छधातुरस्ति, अयमपि तादृशेव, पृच्छज्ञेप्सायां तस्मात् तप्रत्ययः अस्ति इति चिन्त्यताम्। ककारस्य इत्संज्ञा प्रच्छ इति धातुः, प्रच्छधातुः तप्रत्ययः, ककारस्य इत्संज्ञा प्रच्छ तु इत्यस्ति। इदानीं सम्प्रसारणादिकं भवति, प्रु इति भवति इत्यन्यत्, तत्र विचारो नास्ति। किन्तु तप्रत्ययः कित् खलु, जलादिः अस्ति। क्वौ जलादौ किति प्रत्यये परतः छस्य शकारादेशो भवति। छस्य नाम स तु कस्य छस्य, अत्रापि तुगागमः अस्ति। ह्रस्वस्य चेपरे तुक्ष, तत्स्थाने एव श्चुत्वं, चकारः तुगागमः, तुक्सम्बन्धी। तुग्विशिष्टस्य छस्य शकारादेशो भवति, पृषि इति। ततः
अग्रे प्रक्रिया भवति व्रश्चभ्रश्च सृजमिज राजभ्राजच्छकां शः इत्येवं मूर्धन्यषकारः भवति ततः ष्टुत्वं भवति पृष्टं पृष्टवान् इत्यादि भवति भवतु नाम किन्तु अत्र प्रश्नः अस्ति सतुग्रहणं कुतः तुग्विशिष्ट च्वोः इति च् इति सतुक्कस्य छस्य इति किमर्थम् उच्यते मास्तु च्वोः इति लाघवेन उच्चार्यताम् च्वो षूडनुनासिके च तत्र बलात् च्वोः इति कुतः उच्चारणं कर्तव्यम् इत्युक्ते तुङ्निर्देशः कुतः कर्तव्यः अभिप्रायः एषः अस्ति तुग्विशिष्टस्य तुकः ग्रहणं मास्तु शकारस्य केवलस्य शकारादेशो भवतु प्रच्छि इत्यत्र छु इति महाप्राणशकारस्यैव शकारादेशो भवतु यदा शकारस्य स्थाने शकारः जायते शकारमाश्रित्य तुगागमः कृतः तदेवासिके च्युत्वं कृतम् एवञ्च शकारस्य स्थाने वर्णान्तरम् आदिश्यते यदा शकारः भवति तदा निमित्तं नष्टं तुगागमस्य निमित्तं नष्टम् अतः च्युत्वमपि निवर्तते ततः तुगागमोऽपि निवर्तते चेत् पुरुष इत्येव इत्युक्ते यदि चकारः एवं स्वीक्रियताम् एतत् प्रायः ज्ञातमेव स्यात् तुग्विशिष्टस्य चकारस्य शकारादेशो भवति किमर्थं सतुक्कस्य इति वक्तव्यम् इति चेत् यदि केवलस्य चकारस्य शकारादेशः स्यात् तर्हि अत्र पृष्ठमित्यादौ चकारस्य श्रवणं स्यात् कुतः शकारमात्रं निवर्तते आदेशेन निवर्तितः चकारः केवलं तुकः चकारस्तु तथैव श्रूयेत तुकः श्रवणं स्यात् अतः तुग्विशिष्टस्य चकारस्य निवृत्तिः यथा स्यात् इत्येतदर्थं सतुङ् निर्देशः क्रियते च्वोः इति अत एव सूत्रार्थे सतुक्कस्य छस्य शकारादेशः विधीयते एवञ्च इदं च फलं तत्र पृच्छ्यते निमित्तापाये नैमित्तिकस्याप्यपायः इति न्यायः यदि स्यात् सार्वत्रिकः यदि स्यात् तर्हि इह स्थलेपि छकारस्य स्थाने शकारादेशे सति तुकः निमित्तं नष्टम् इत्यतः नैमित्तिकस्य तुकः अपि अपायः निवृत्तिः स्यादेव इति कृत्वा चकारस्य श्रवणं नास्ति तस्मात् सतुङ् निर्देशः व्यर्थः स्यात् खलु सः व्यर्थः सन् ज्ञापयति निमित्तापाये नैमित्तिकस्याप्यपायः इति न्यायः अनित्यः अतः अनित्यत्वात् कश्चन शब्दः तस्य न्यायस्य अनित्यत्वात् कदाचित् अत्र न प्रवर्तेत अप्रवृत्तौ सत्यां सतुङ् निर्देशः यदि न स्यात् तर्हि चकारेण चकारस्य निवृत्तिः स्यात् न तु तुग्विशिष्टस्य इति कृत्वा दोषः स्यात् चकारस्य श्रवणं स्यात् श्रूयते वा एवञ्च किं स्यात् निमित्तापाये नैमित्तिकस्याप्यपायः इति न्यायः यदि नित्यः स्यात् तर्हि इह तेनैव न्यायेन तुकः निवृत्तिः सम्भाव्यते इत्यतः सतुङ् निर्देशः व्यर्थः स्यात् व्यर्थः संज्ञापयति सः न्यायः अनित्यः न्यायस्य अनित्यत्वे कदाचित् तत्र अप्रवृत्तौ न्यायस्य अत्र अप्रवृत्तौ तुकः श्रवणं स्यात् अतः सतुङ् निर्देशः सार्थकः तुग्विशिष्टस्य भवति आदेशः इति उक्तम् एवञ्च एतावता किं कृतं न्यायस्य अनित्यत्वम् उक्तम् एवञ्च प्रकृते च्वोः इति निर्देशः ज्ञापकः इत्युक्तम् अतः निमित्तापाये इति नास्ति तुग्विशिष्टस्य एव अत्र
उचिच्छिषति इति खलु अस्ति। तुग्विशिष्टस्यैव भवति द्वित्वम्। निमित्तापाये नैमित्तिक विशिष्टस्यैव भवति, निमित्तापाये नैमित्तिकस्याप्यपायः इति न्यायः अनित्यः इति कृत्वा न प्रवर्तेत। ततश्च अभ्यासे चकारस्य श्रवणं भवितुम् अर्हति, दोषो नास्ति। एवञ्च इष्टं रूपं सिद्ध्यति उचिच्छिषति इति यदुक्तं तत् सम्यगेव। तत्र दीक्षितैः नैमित्तापाये नैमित्तिकस्याप्यपायः इत्यत्र तस्य न्यायस्य अनित्यत्वे प्रमाणान्तरं दीयते। विस्तरेण तत् प्रायः निजन्तप्रकरणे ज्ञातं स्यात्, तथापि मया किञ्चित् उच्यते। बहुविस्तरेण न उच्यते, संक्षिप्य उच्यते। तत्र कंसवधमाचष्टे प्रकृतविषयं स्मरामः, मध्ये विचाराः आयान्ति चेत् कदाचित् प्रकृतो विषयः विस्मर्येत। तस्मात् उचिच्छिषति इति एकत्र रूपसिद्धिः कृता वर्तते। इदानीं विचारान्तरं गच्छामः। कंसवधमाचष्टे, कंसवधम् आचष्टे इत्यर्थे तत्र कंसं घातयति इति रूपमिष्टम्। कंसवधमाचष्टे इति कंसवधः नाटकम् आख्यानं क्रियते, कंसवधस्य आख्यानम् अभिनयः क्रियते। कंसवधम् आचष्टे, कंसवधं करोति। तत्र नाटकसन्दर्भे कंसवधं करोति पात्रधारी, श्रीकृष्णस्य पात्रधारी कंसवधं, कंसस्य वधं करोति। कंसं घातयति इति प्रयोगः तत्र इष्टः। कंसवधशब्दो वर्तते, तत् कथं कंसवधः इति? कंसं घातयति इति अर्थः तस्य। हनधातोः अप्प्रत्ययः, प्रकृतेः वधादेशश्च। हनश्च वधः इति सूत्रं कृतन्तप्रकरणे। अप्प्रत्ययः तेन सह वधादेशश्च विधीयते। वधादेशे सति वध इति रूपं सिद्ध्यति। भावे अपप्रत्ययः वधः इति भवति, हननम् इत्यर्थः। इदानीं कंसं घातयति इति खलु अस्ति। कंसं घातयति, कंसस्य वधम् आचष्टे। कंसस्य वधम् इत्यत्र कंसस्य इति किं कारकं? षष्ठी वर्तते। इदानीं कृदन्तमेतत्, कृद्योगे कर्तरि कर्मणि च षष्ठी स्यादित्यस्ति। कंसस्य वधः कंसवधः, कंसस्य इति षष्ठी, कर्मणि षष्ठी। अतः कंसस्य वधः कंसवधः, कंसवधम् आचष्टे इत्यर्थः अत्र विवक्षितो वर्तते। तत्र कंसवधशब्दात् निच् प्रत्ययो भवति। निच् प्रत्ययः तत्र अस्ति वार्तिकम्। आख्यानात् कृतस्तदाचष्टे कृल्लु प्रकृतिप्रत्यापत्तिः प्रकृतिपच्चकारकम् इति वर्तते एकं वार्तिकम्। आख्यान कंसवधः इति आख्यानं खलु वर्तते। आख्यानात् कृतः कृदन्तात् तदाचष्टे इत्यर्थे, कंसवधमाचष्टे इति उक्तं, तदाचष्टे इत्यर्थे कृल्लुक् भवति। निचि निचि परतः कृल्लुक् भवति, कृत्प्रत्ययस्य लुक् भवति इति उच्यते। अत्र कृत्प्रत्ययः कः अस्ति? वध इत्यत्र अपप्रत्ययः, अपः निवर्तिः अस्ति। प्रकृतिप्रत्यापत्तिः सहैव तदा अपप्रत्ययस्य निवृत्तौ किं भवति? प्रकृतेः प्रकृतिप्रत्यापत्तिः भवति। इत्युक्ते वध इति रूपं कथं साधितमस्माभिः? हनधातोः अपप्रत्ययः, तस्य वधादेशः वधः इति रूपं निष्पादितम्। अपप्रत्ययस्य लुक् भवति। ततः प्रकृतिः प्रकृतिप्रत्यापत्तिः, प्रत्यापत्तिः इत्युक्ते स्वरूपात् प्रच्युतस्य पुनः स्वरूपे अवस्थानं प्रत्यापत्तिः इति उच्यते। स्वस्वरूपात् प्रच्युता अस्ति प्रकृतिः, अनिति प्रकृतिः अपप्रत्यये सति वधादेशेन अपहृता, अनिति प्रकृतिः वधादेशेन अपहृता अस्ति। पुनः प्रकृतिप्रत्यापत्तिः स्वरूपे अवतिष्ठते, स्वरूपेण अवतिष्ठते।
प्रकृतिः न धातुः। एवञ्च किं भवति अप्रत्ययस्य नित्यस्यत्र अप्रत्ययस्य निवृत्तौ वध इत्यत्र योऽयं प्रकृतिविशेषः वर्तते हन् इति वध इति सः पूर्वरूपं प्राप्नोति। प्रकृतिः अप्रत्ययस्य प्रकृतिः अनधातोः अप्रत्ययो विहितः अतः हन् इति तत् प्रकृतिरूपं भवति आदेशः निवर्तते इत्यर्थः। एवञ्च हन् इति जातम्। अनन्तरं कंसस्य वधः कंसवधः इति कृतम् अस्माभिः। कंसस्य इति कर्मणि षष्ठी इति खलु उक्तं कर्मकारकं वर्तते। प्रकृतिवच्च कारकं कारकं प्रकृतिवत् प्रकृतिः यदा आसीत् तदा हन् इति तदा कारकं किमासीत् कर्मकारकमासीत् तत्कारकं पुनः भवति। कारकमपि पूर्वरूपम् आपद्यते कंसस्य वधः इत्यत्र अतः कंसम् इति भवति कर्मकारकं द्वितीयान्तं तत्र कंसं हन् निच् इत्यस्ति। अत्र हनुमतः लाङ्गूलमेव दीर्घं भवति विचारस्तु अल्पः। अत्र निमित्तापाये निमित्तिकस्याप्यः इति न्यायस्य अनित्यत्वं बोधयितुम् इदं ज्ञापकमुच्यते किन्तु विस्तरेण वक्तव्यम् आपतितं। कंसं हन् इ इत्यस्ति इदानीं स्वरूपं कंसवधशब्दात् निच् प्रत्यये सति इदानीं स्वरूपं किमस्ति कृत्प्रत्ययस्य ऋक् इदम् आख्यानम् आचष्टे आचष्टे कथयति इत्यर्थः। आख्यानं कंसवधम् आचष्टे कंसं घातयति इति कंसवधम् कंसवधं कथयति इति तदा कंसं घातयति इति रूपं तत्र इष्टं। कंसवधशब्दात् निच् प्रत्ययः तत्र अप्रत्ययस्य लुक् वध इत्यत्र हनश्च वधः इत्येवम् अपप्रत्ययः वधादेशस्य तत्र अपप्रत्ययस्य कृत्प्रत्ययस्य लुक् प्रकृतिप्रत्यापत्तिः प्रकृतिः पूर्वरूपं प्राप्नोति प्रकृतिप्रत्यापत्तिः कारकमपि प्रकृतिवद् भवति। एवञ्च कंसं हन् निच् इत्यस्ति। एवं स्थिते प्रक्रिया उच्यते। तत्र अतौ पदायाः इति वृद्धौ कंसं हान् इति जातं। तत्र हनस्थो चिन्नलोः इत्येवं नकारस्य चकारः चजोः कुगिन्यतोः इत्येवं हकारस्य घकारः घात् इ घातयति कंसं घातयति इति रूपं निष्पद्यते। पूर्वं तु एतदेव रूपम् आसीत्। कंसं घातयति इति नासीत् निच् प्रत्ययः इदानीं कृतः। कंसं कंस इति कर्मकारकमासीत् हरधातुरासीत् अपप्रत्ययः आसीत् वधादेशः कृतः कंसवध इति रूपं सिद्धं कंसवधम् आचष्टे इत्यर्थे पुनः इदानीं प्रकृतिप्रत्यापत्तिः जाता अस्ति। कंसं हन् निच् अस्ति तदा प्रक्रिया प्रवर्तते। अनर्थवचिन्नलोः कूयोः चजोः कुहिण्यतोः इत्येवम् अला हूहन्तेर्जनिनेषु इति कुत्वं कुत्वेषति घातयति कंसं घातयति इति रूपम् इष्टं। तत्र इदं तु प्रक्रिया इयं तु प्रक्रिया। तत्र विचारः प्रकृतिप्रत्यापत्तिः इति खलु उक्तं। कृल्लुक् प्रकृतिप्रत्यापत्तिः इति उक्तम्। प्रकृतिप्रत्यापत्तिः इति प्रकृतेः पुनः पूर्वरूपावस्थानं भवति इति खलु अर्थः। प्रत्यापत्तिः कुतः उच्यते प्रकृतिप्रत्यापत्तिः कुतः उच्यते कुतोऽयं प्रश्नः इति चेत् तत्र हनश्च वधः इति सूत्रेण वधादेशः अपप्रत्ययः भवति वधादेशश्च विधीयते। तर्हि तत्र वधादेशस्य निमित्तम् अपप्रत्ययः इति उक्तं भवति। अपप्रत्ययस्य निवृत्तिः यदा जायते तदा वधादेशस्यापि निवृत्तिः वक्तव्या। निमित्तापाये नैमित्तिकस्याप्यपायः। अपप्रत्ययस्य निवृत्तौ सत्यां नैमित्तिकस्य वध इति आदेशस्यापि निवृत्तिर्भवति। निवृत्तिर्भवति इत्युक्ते हन आदेशस्य निवृत्तिः इत्यस्य अर्थः लोपः इति न। आदेशः निवर्तते पूर्वरूपं भवति हन् इत्येव भवति। अतः आदेशस्य निवृत्तिः भवति पूर्वरूपं स्वयमेव भवति। प्रकृतिवत् इति न वक्तव्यं प्रकृतिप्रत्यापत्तिः इति न वक्तव्यं। तत् कथयितुः कोऽभिप्रायः निमित्तापाये नैमित्तिकस्याप्यपायः इति इह न प्रवर्तते। सः न्यायः अनित्यः। अतः
प्रकृतिप्रत्यापत्तिर्न स्यात् इत्यतः प्रकृतिप्रत्यापत्तिः अनेन वार्तिकेन उच्यते। एवञ्च प्रकृतिप्रत्यापि वचनारम्भात् ज्ञापकात् निमित्तापाये नैमित्तिकस्याप्यपायः इति न्यायः अनित्यः इति लभ्यते। एतावदेव। तत्पूर्वम् एकेन प्रमाणेन तस्य अनित्यत्वं क्षोः इति प्रमाणेन अनित्यत्वं सूचितं, प्रमाणान्तरं दर्शयितुं शक्यते। कं सङ्घातयति तत्र बालमनोरमाकारः शङ्कते। एतावद् अवगतम् इति अहं चिन्तयामि। बालमनोरमाकारेण चिन्त्यते भवद्भिः निमित्तापाये नैमित्तिकस्याप्यपायः इति अवतारितः अत्र, तत् कथं सङ्गच्छताम्? कुतः इति चेत् अत्र अप् प्रत्ययः हनधातोः अपप्रत्यये सति वध इति आदेशे सति वधः कंसस्य वधः कंसवधः इति रूपं खलु निष्पादितं। हनश्च वधः इति सूत्रं तत्र हनश्च वधः इति सूत्रेण युगपदेव अपप्रत्ययोऽपि विधीयते वधादेशोऽपि विधीयते। हनश्च वधः इत्यस्ति। वस्तुतः तत्र वध इति श्रुतत्वात् वध एव पूर्वं भवति। ततो विचार्यमाणे सूक्ष्मेक्षिकया विचार्यमाणे अपप्रत्ययः अन्वयि रुदोरप् अप् इति वर्तते अनुवर्तते, साक्षात् सूत्रे निर्दिष्टः नास्ति अपप्रत्ययः। हनश्च वध इति आदेशस्तु साक्षात् निर्दिष्टः। श्रुतानुमितयोः शतसम्बन्धो बलवान् इति वर्तते। बालमनोरमाकारः एतत् न कथयति, किं कथयति सः? तयोः निमित्तनिमित्तिभावो नास्ति इति तस्य अभिप्रायः। तयोः वध इति आदेशस्य एवम् अपप्रत्ययस्य अपप्रत्यये परे वधादेशो भवति इति न लभ्यते। युगपदेव एतद् उभयमपि विधीयते सूत्रेण इति तस्य अभिप्रायः। तस्मात् निमित्तनिमित्तिभावः नास्ति इत्यतः निमित्तापाये नैमित्तिकस्याप्यपायः इति वक्तुं न शक्यते। अतः तन्न्यायस्य अनित्यत्वज्ञापनम् अनेन कर्तुं न शक्यते इति आशयः। अतः वस्तुतः तत्र इतोपि अग्रे गत्वा एतद् विचारयितुं शक्यं। बालमनोरमाकारः तदा सम्यगेव। वस्तुतः हनश्च वधः इत्यत्र वध इति वधादेशः साक्षात् निर्दिष्टः अस्ति। श्रुतः श्रौतत्वं वर्तते तस्य। अपप्रत्ययः इह साक्षात् न निर्दिष्टः। एतादृश ये रीतिः अस्माभिः स्वीक्रियते यतः अपप्रत्ययः अनुवृत्त्या लभ्यते। यथा दिन्विकृण्यो रच इत्यत्र तत्र अतो लोपः इति लोपः प्रवर्तते धिन्वन्ते इत्यत्र। प्रसङ्गात् कथयामि। धिनोति धिनुतः धिन्वन्ते इति खलु वर्तते। धिविप्रीडने दित्वा धिनवु धि इत्यवस्थायां तिंशित् सार्धातुकं धिन्विकृण्यो रच इति वर्तते। अनेन सूत्रेण अकारः अन्तादेशो भवति धिनवु इत्यस्य। एवम् उविकरणप्रति युगपदेव विधीयते। युगपदेव विधीयते चेत् उप्रत्ययमाश्रित्य झिन उ ति इत्यवस्थायाम् उप्रत्ययमाश्रित्य उप्रत्ययस्य आर्धधातुकसंज्ञा वर्तते। उप्रत्ययमाश्रित्य अतो लोपः इत्येवम् अकारस्य लोपः कर्तव्यः भवति। परन्तु युगपत् अनेन विधीयते चेत् उभयम् आर्धधातुक उपदेशकाले यदकारान्तमङ्गम् अकारान्तमङ्गं नासीत्। युगपदे उभयम् उपदिश्यते इत्यतः आर्धधातुक उपदेशकाले अकारान्तम् अङ्गं न लभ्यते। तस्मात् श्रुतानुमितयोः श्रुतसम्बन्धो बलवान् इति न्यायमाश्रित्य अकारादेशस्य साक्षात् श्रुतत्वात् पूर्वं प्रवृत्तिः ततः उविकरणस्य प्रवृत्तिः इति तत्र यथा उच्यते तदा आर्धधातुकस्य उ इति प्रत्ययस्य उपदेशकाले अकारान्तम् अङ्गम् इति लभ्यते। तस्य अकारस्य लोपः जायते। तस्मात् श्रुतसम्बन्धस्य बलवत्वं स्वीकृत्येव तत्र निर्वाहः कर्तव्यः। तद्वदीहापि कर्तुं शक्यते। बालमनोरमाकारेण तद्विरुद्धमिति न, बालमनोरमाकारेण सम्पादितः अर्थः एवं सम्पादयितुं शक्यते। अतः हनश्च वधः इति वधादेशे एव पूर्वं प्रवर्तते। अनन्तरम् अनुमितत्वात्
अनुवृत्त्या स्वीकृतत्वात् अप्रत्ययस्य अनन्तरं प्रवृत्तिः अतः अनयोः निमित्तनिमित्तिभावो न भवति निमित्तनिमित्तिभावो न भवति इत्यंशैव बालमनोरमा कृता उच्यते तदेव मया एवं समर्थ्यते अतः वधादेशः पूर्वं प्रवर्तते अनन्तरम् अप्रत्यये सति ततः वधादेशः इति न अतः प्रकृते तु तत्र किम् उक्तम् अपप्रत्ययः निमित्तम् इति स्वीकृत्य निमित्तस्य कृल्लुक् कृत्प्रत्ययस्य लुकि सति वधादेशस्य निवृत्तिः शक्यते खलु तत् कर्तुं न शक्यते निमित्तापाये निमित्तिकस्य अपायः इति न्यायः अत्र अवतारयितुं न शक्यते न्यायः प्रसङ्गो नास्ति इति उच्यते तस्मात् उदाहरणान्तरमेव अत्र ध्येयम् इति बालमनोरमाकारस्य आशयः सः शेखरे उक्तम् इति सः कथयति शेखरकृतः आशयः बालमनोरमाकारेण उच्यते प्रायेण तत्र तेन उच्यते एतन् न्यायस्य अनित्यत्वाय नक्षत्रयोगे ज्ञि इति वर्तते भाष्ये वार्तिकम् नक्षत्रयोगे ज्ञि यथा पुष्ययोगं जानाति पुष्ययोगं जानाति पुष्ययोगं जानाति इत्यर्थे पुष्ययोगशब्दात् निच् प्रत्ययो भवति जानाति इत्यर्थे तत्र पुष्येण योजयति इति पुष्ययोगशब्दः कथं निष्पन्नः योगः युजधातोः घञ् प्रत्यये योगः इति पुष्येण योगः पुष्ययोगः पुष्ययोगं जानाति नक्षत्रं पुष्येति पुष्ययोगं जानाति इत्यर्थे पुनः इदानीं पुष्ययोगशब्दः निच् प्रत्ययः तत्र एवमस्ति आख्यानात् कृतस्तथा चष्टे लुक् प्रकृतिवच्यकारकम् इति उक्त्वा अनन्तरं कतिचन वार्तिकानि नक्षत्रयोगे ज्ञि इत्यस्ति अतः अत्र जानाति इत्यर्थे पुष्ययोगशब्दात् निच् प्रत्यये सति तत्र तस्मिन् वार्तिके प्रकृतिप्रत्यापत्तिः इति अनुवर्तितं प्रकृतिप्रत्यापत्तिः इति उच्यते अत्र कृल्लुक् भवति कृल्लुक् प्रकृतिप्रत्यापत्तिः इत्यस्ति कृल्लुक् नाम अत्र कृत्प्रत्ययः कः योगस् इति शब्दे घञ् प्रत्ययः सः निवर्तते कृल्लुक् लुका निवर्तते घञः निवर्तिः प्रकृतिप्रत्यापत्तिः इति उच्यते प्रकृतिप्रत्यापत्तिः युज इति भवति युज धातुः खलु तत्र प्रकृतिवच्यकारकं पुष्येण योजयति इत्यर्थः निच् प्रत्ययः अस्ति अत्र योजयति पुष्येण योजयति पुष्ययोगं जानाति पुष्येण योजयति इति भवति अत्र वक्तुं शक्यते कुतः योगशब्दः अस्ति खलु प्रकृतिप्रत्यापत्तिरुक्ता प्रकृतिः नाम युज् इति धातुः खलु तत्र प्रकृतिप्रत्यापत्ति युग् इत्यत्र सर्वस्य धातोः स्थाने कोऽपि आदेशः न विहितः अस्माभिः किन्तु यदा घञ् प्रत्ययः विहितः अस्ति तत्र चजोः कुघिण्यतोः इत्येवं जित् प्रत्ययं घञ्म् आश्रित्य कुत्वं विहितं चजोः कुघिण्यतोः इति तस्य निवृत्तिः भवति इति उच्यते प्रकृतिप्रत्यापत्ति इत्यनेन कुत्वस्य निवृत्त्या प्रकृतिरूपं प्राप्नोति धातुः इत्येव उच्यते अत्र इदानीं वक्तुं शक्यते घञ् निमित्तीकृत्य खलु कुत्वं विधीयते घिति इति घितः घयः निवृत्तौ सत्यां निमित्तस्य निवृत्तौ सत्यां नैमित्तिकस्य स्वयमेव निवृत्तिः जायते कुत्वस्य तथा प्रकृतिरूपं स्वयमेव सम्पद्यते इति कृत्वा प्रकृतिप्रत्यापत्तिवचनं तत्र न वक्तव्यं तथापि उच्यते तदेतद्व्यर्थीभूय ज्ञापयति निमित्तापाये नैमित्तिकस्यापायः इति अनित्यः इति अनित्यत्वात् अनित्यत्वे इदं ज्ञापयति अतः कदाचित् यदि न प्रवर्तेत तर्हि अत्र कुत्वस्य निवृत्तिः न स्यात् निवृत्तिः न स्यात् अतः प्रकृतिप्रत्यापत्तिवचनं सार्थकम् इति एतत् नक्षत्रयोगे ज्ञि तथा पुष्ययोगे ज्ञि इत्यस्ति
उदाहरणं तद् भाष्यकारेण उक्तं नक्षत्रयोगे ज्ञि इति वार्तिके प्रत्यापत्तिवचनं यद् अनुवर्तितं तज्ज्ञापकं निमित्तापाये नैमित्तिकस्याप्यपायः इत्यस्य अनित्यत्वे इति एतावता उक्तं भवति। अतः सः न्यायः अनित्यः इति कृत्वा तुकः निवृत्तिः न जायते अभ्यासे तुकः श्रवणं भवति तुक्तानिकचकारस्यैव श्रवणं भवति उचिच्छिषति इति रूपं सिद्ध्यति इति एतद् अवगतम् इति अहं चिन्तयामि। यतोहि विचार एव महान् तत्र जातः रूपं तदेव उचिच्छिषति इत्येव रूपम्। इतः परं तत्र यत्र विशेषः अस्ति तत्रैव उच्यते इङ् अध्ययने इति धातुरस्ति। इङ् अध्ययने अधीते अधीयाते अधीयते इति रूपम्। अधीयानं प्रयोजयति इत्यर्थे अध्यापयति इति रूपं भवति। अध्यापयति तत्र इणोगालुङि नौ गमिरबोधने सनि च इङश्च इति वर्तते। इङ् धातोः गा इति आदेशः अध्यगीष्ट इति रूपं भवति लुङि। इङश्च गाङ्ग्लिटि अतिजगे इति भवति। विभाषा लुङ्दृङोः विकल्पेन लुङि लृङि च विकल्पेन गा आदेशः भवति। इणो गालुङि नौ गमीरबोधने सनि च इङश्च गाङ्ग्लिटि गाङ्गादेशो भवति। गाङ्गादेशो भवति। विभाषा लुङ्दृङोः तत्र अध्यगीष्ट इति रूपं भवति। अध्यगीष्ट अध्यगीषाताम् अध्यगीषत इति अस्ति। भवतु तत्र विचारो नास्ति अस्माकम्। अध्यापयितुमिच्छति इत्यर्थे सन्प्रत्ययः प्रक्रिया वक्तव्या खलु। अध्यापयति ण्यन्ते भवति। तत्र ण्यन्ताद् यदा सन् भवति तदा कश्चन विशेषो वर्तते तद् ज्ञातव्यम्। अतः अधिपूर्वक नित्यम् अधिपूर्वकः इङ् धातुः इङ् धातुः इङ् अध्ययने नित्यम् अधिपूर्वः अधि इत्यस्ति। इदानीं सन् प्रत्ययः यदा विवक्षितः सन् प्रत्ययः निच् निजन्तात् सन् निच् प्रत्ययः भवति। यदा सन् प्रत्ययः सन् विवक्षितः तत्र सूत्रमस्ति नौ च संश्चगोः नौ च संश्चगोः विभाषा लुङ्गृगोः नौ च संश्चगोः इत्यस्ति। अनेन गाङ्गादेशेऽपि विधीयते। सूत्रस्य कः अर्थः? संश्चगोः नौ गाङ्गादेशः वास्य सन्परे नौ चङ्परे च नौ गाङ्गादेशः वास्य इनः। यदा सन्प्रत्ययः अस्ति सन्प्रत्ययस्य सन्परे नौ इति खलु वर्तते तदा इङ् धातोः गाङ्गादेशो भवति। गा अधि गा इत्यस्ति। इदानीं निच्चस्ति अत्र पुगागमः भवति। अर्तिः क्रीव् लीरी क्नुयि क्ष्माय्यातां पुङ्गणौ निचन्निमित्तीकृत्य पुगागमः जायते। गाप् इति जातम्। अध्यापयितुमिच्छति इति अर्थः विवक्षितः ण्यन्तात् सन्। इदानीं गाप् इत्यस्ति गापि इति जातं। सा सम्प्रति सन्नन्तस्य द्वित्वं कर्तव्यं। सन्नन्तस्य द्वित्वम् इत्युक्ते इदानीम् अजादित्वं नास्ति नष्टं गादेशे सति प्रथमस्य एकाचः द्वित्वं भवति। गाप् इत्यस्य द्वित्वं भवति। गाप् गाप् ई स इत्यस्ति। पूर्वोऽभ्यासः हलादिशेषः ह्रस्वः कुः अश्चुः अभ्यासे चर्चा इत्येतेषु कार्येषु कृतेषु ज गाप् ई स इति जातम्। इदानीं
सन्यतः इति अभ्यासस्य इत्थं क्रियते। जि अधीति वर्तते। जिगापि अधिजिगापि अत्र सनमाश्रित्य सनः इडागमः अपि जायते, सनः इडपि भवति। अधिजिकापि इति जातं गुणः सार्वधातुकार्धातुके इति गुणः। ण्यन्तस्यापि धातुसंज्ञा वर्तते खलु, अतः तत्र गुणः भवति सार्वधातुकार्धातुके। अधिजिगापे एतत् निच्च अधिजिगापे ततः गुणः अयादेश अधिजिगापयिष इति भवति। सनः षत्वे अधिजिगापयिषति तदेव रूपं प्रदर्शितम् इति मन्ये। अधिजिगापयिषति इत्येव खलु रूपमस्ति। अधिजिगापयिषति इति रूपमस्ति। तत्र गाङ् इति ङित्वमस्ति, अनुदात्तगिर आत्मनेपदमित्यस्य विषयः अस्ति, तथापि ण्यन्तात् खलु सन्। प्रकृतेः गाङादेशेऽपि ण्यन्तात् सनि यदा ण्यन्ते ङित्वं नास्ति, अतः तत्र अधिजिगापयिषति परस्मैपदमेव भवति। अधिजिगापयिषति यदा न भवति, यदा न भवति इत्युक्ते गाङादेशः विकल्पेन भवति। सन्परेणौ गाङादेशः विकल्पेन भवति इति उक्तं। तस्मात् यदा न भवति तदा तदा सन्प्रत्ययः यदा विवक्षितः नौ च संश्चगोः इति विवक्षायामेव क्रियते। तत्र इदं मनसि धर्तव्यम्। किमिते नौ च संश्चगोः गाङादेशः मया पूर्वं प्रदर्शितः सन्परे णौ इत्युक्ते सन्यदा विवक्षितः तदा एव इति वक्तव्यम्। इदानीं यदा णिच् प्रत्ययः क्रियते क्रीं जीनाण्णौ इत्येवम् आकारादेशः विधीयते धातोः। णिच् प्रत्ययः अस्ति खलु, तस्मात् इङः स्थाने आकारादेशो भवति। क्रीं जीनाण्णौ क्री इङ् जि एतेषां नौ परतः आत्वं भवति। क्रीं जीनाण्णौ अयम् आकारादेश आत्वं भवति। आत्वे सति इदानीम् आकारान्तत्वं भवति। अर्तिह्रीं लिरि क्रुयि क्ष्माय्यातां पुङ्लौ इत्येवं पुगागमः भवति। आप् इति भवति। आप् इति जातम्। इदानीं सन्प्रत्ययः अस्ति, इडागमः अस्ति। सन्निगोः इति द्वित्वं कर्तव्यं। सम्प्रतितो हलादित्वं नास्ति, अजादित्वम् अस्ति धातोः। द्वितीय एकाच्भागस्य द्वित्वं कर्तव्यं। तत्र द्वितीय एकाच्भागः कः? पो इ इति अस्ति। पो इ पि शब्दः अस्ति द्वितीय एकाच्भागः। अतः तस्य द्वित्वे आ पि पो इ इसा इति अस्ति। तथा सति पूर्वोऽभ्यासः हलादिशेषः ह्रस्वः सर्वं कार्यं क्रियते। अद्यापि उत्तरखण्डे पि इत्यस्ति, तत्र गुणे सति अयादेशे अध्यापिपयिष अध्यापिपयिषति अधीति योजनीयम्। अध्यापिपयिषति इति रूपं भवति। अध्यापयितुमिच्छति अधिजिगापयिषति इति एकं रूपम्, अध्यापिपयिषति इति द्वितीयं रूपं भवति। एवमेव नौ च संश्चगोः इत्यस्ति खलु। नौ च संश्चगोः इति सूत्रद्वयं वर्तते। नौ च संश्चगोः इति सूत्रद्वयं वर्तते। एकं तु इदानीम् उक्तम् इङः गाङादेशविधानाय, अन्यत् विभाषाश्वेः नौ च संश्चगोः इत्यस्ति। आकारः समानः तयोः सूत्रयोः, तस्मात् ताभ्यां सूत्राभ्याम् इति कार्यद्वयं निर्दिश्यते। एकेन सूत्रेण इदानीं गाङादेशः तद्विषये ज्ञातः अस्ति। इतः परं श्वयतेः सम्प्रसारणविषये वक्ष्यते। तद् अग्रिम अवधौ तत्पश्यामः, श्वः पश्यामः। एतावदत्र विरन्तुमिच्छामि।
मङ्गलं कुर्मः। संशयः यदि अस्ति तर्हि कृपया सन्देशं प्रेषयन्तु इति वक्तुम् इच्छामि। श्रौत्रार्हन्ति चणैर्मुण्डैर्महर्षिभिरार्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरा। धन्यवादः।